तस्यै देव्यै नमो नमः नमः श्रीयतिराजाय विवेकानन्दसूरये सच्चित्सुखस्वरूपाय स्वामिनेतापहारिणे गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरु साक्षात् परम ब्रह्मा तस्मै श्री गुरवे नमः अनेक जन्म संप्राप्त कर्म बंध विदाहिने आत्मज्ञान प्रदानेन तस्मै श्री गुरवे नमः नमः शिवाय शांताय कारणत्रय हेतवे निवे मेश्वर सर्वमङ्गलमाङ्गल्ये शिवे शरण्ये त्र्यम्बके देवी नारायणी नमोस्तुते ते <coughs> या देवी सर्वभूतेषु मातृरूपेण संस्थिता नमस्तस्यै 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 नमो नमः वक्रतुण्डमहाकाय कोटिसूर्यसमप्रभा निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा ॐ गं गणपतये नमः ॐ सरस्वत्यै नमः ॐ ह्रीं श्री ललिता ललितापरमेश्वरे मात्रे नमः ॐ श्री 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 श्रीरमासमेत श्री श्री श्रीसत्यनश्लोकानि <laughs> ఉండే ధ్యాన శ్లోకాలు మేము ఈ పుస్తకాలు చూసుకోండి పేజ్ నెంబర్ మా తేడా ఉండవచ్చు గీతా పుస్తకాలు కానీ నాది ఈ మూలం మాత్రమే ఉండే పుస్తకంలో నాలుగవ పేజీ అత ధ్యాన పార్థాయ ప్రతి బోధితాలతో కానీ అందరికీ తెలియనిపి